धीरैरङ्गैस्तुष्ट्वा घोषस्तनूभिर्व्यसे महि देवहितञ्जदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च हरिः ॐ द्यौः शान्तिरन्तरिक्षघ्नो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः समीहसे ततो नो अभयं कुरु षण्णः कुरु प्रजाभ्यो भयन्नः पाशुभियः ओम शांति शांति शांति। बहुत धन्यवाद आपका। अब मैं आज के वक्ता का परिचय कराने के लिए श्री गोविंद गुरु यूनिवर्सिटी गोधरा के संस्कृत विभाग के कार्यवाहक निर्देशक डॉक्टर राजेश व्यास साहब से विनती करूंगा कि वो हमारे वक्ता का परिचय कराए। व्यास साहब। साहब अनम्यूट करो। अनम्यूट व्यास साहब अनम्यूट कर दो माइक। जी नमस्कार। आज के हमारी व्याख्यान श्रेणी के वक्ता प्रोफेसर डॉक्टर नीलाभ तिवारी जी हैं। नीलाभ तिवारी जी वर्तमान में सेंट्रल संस्कृत यूनिवर्सिटी भोपाल में डिपार्टमेंट ऑफ एजुकेशन में आप कार्यरत हैं। आपने बीए एमए देवी अहल्या यूनिवर्सिटी इंदौर से किया है। एमफिल आपने मदुराई कामरेज यूनिवर्सिटी से किया है। पीएच की पदवी आपने राष्ट्रीय संस्कृत संस्थान न्यू दिल्ली से प्राप्त की है। इसके साथ ही आपने ज्योतिष विषय में आचार्य की भी पदवी प्राप्त की है एपीएस यूनिवर्सिटी रीवा से। बीएड आपने राष्ट्रीय संस्कृत संस्थान न्यू दिल्ली से किया है और एमएड श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठ न्यू दिल्ली से आपने किया है। आपने 2 बार नेट उत्तीर्ण किया है। एक बार आपने एजुकेशन में और एक बार ट्रेडिशनल संस्कृत में आपने नेट उत्तीर्ण की है। आपको अब तक 3 गोल्ड मेडल प्राप्त हुए हैं। बीए और एमए में देवी अहल्या यूनिवर्सिटी इंदौर से आपको गोल्ड मेडल प्राप्त हुआ है और एमएड में लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठ से आपको गोल्ड मेडल प्राप्त हुआ है। 2014 राष्ट्रीय संस्कृत संस्थान से आपको संस्कृत भूषण अवार्ड प्राप्त हुआ है। वर्तमान में आप श्री सोमनाथ संस्कृत यूनिवर्सिटी के एकेडमिक काउंसिल के मेंबर के रूप में अपनी सेवा दे रहे हैं। पाणिनि संस्कृत एवं वैदिक यूनिवर्सिटी उज्जैन के आप एग्जीक्यूटिव काउंसिल के मेंबर भी रह चुके हैं। अब तक आपकी 8 पुस्तकें प्रकाशित हुई हैं। 12 अलग अलग रिसर्च जर्नल में आप एडिटर भी रहे हैं। 35 से ज्यादा आपके रिसर्च पेपर पब्लिश्ड हुए हैं। आज आप संस्कृत कक्षा इस विषय पर अपना व्याख्यान देंगे। इस व्याख्यान श्रेणी में
आपका बहुत बहुत स्वागत है। नमस्कार। धन्यवाद व्यास साहब आपका। अब मैं आज के हमारे वक्ता समादरणीय तिवारी साहब को विनती करूंगा कि वो हमें अपनी वाणी से परितृप्त करे। मिलाप तिवारी साहब। वागर्धाविव संप्रक्तौ वागर्ध प्रतिपत्तये जगतः पितरो वन्दे पार्वती परमेश्वरौ। व्याख्यानस्य माध्यमं संस्कृतमेव स्यात् इति सूचना अस्ति, अतः संस्कृतेनैव वच्मि। अद्यतन विषयः संस्कृतकक्षा इति संस्कृतविकासस्य मूलकेन्द्रम्। एषः चर्चायाः विषयः तु अस्ति, किन्तु मम दृष्ट्या कार्यकरणस्य कर्मणः विषयः अधिकः अस्ति। एका घटना वा एका कथा, लघुवी कथा अस्ति, तया अहम् आरम्भं करोमि, तत् श्रुत्वा वयम् अग्रे चलामः। यत् एकदा वाचः मौनं द्वयोः मध्ये विवादः समुत्पन्नः। कथं विवादः? यत् वाणी कथयति यत् अहं श्रेष्ठः, मौनं कथयति यत् अहं श्रेष्ठं। द्वयोर्मध्ये कः श्रेष्ठः? परस्परं बहु विवादः जातः। तर्कः वितर्कः द्वयोरपि क्रियते स्म। अनन्तरं निर्णयः जातः, न वयं ब्रह्मणः समीपं चलामः, यथा ब्रह्मा वक्षति तथैव अस्माकं निर्णयः। तत्र गच्छन्ति, समयः नास्ति चेत् ब्रह्मा अन्यस्मिन् कार्ये व्यापृतः, अतः विष्णोः समीपं गच्छति। तत्र परस्परं यत् स्वकीयं प्रतिपादयन्ति। वाणी वदति यत् जनाः यदि स्वकीयविचारस्य अभिव्यक्तिम् इच्छन्ति तर्हि ममेव आश्रयः। वाण्याः आश्रयं विना विचाराभिव्यक्तिः न शक्यते। किन्तु मौनं वदति यत् वाण्याः अथवा अभिव्यक्ति तु आरम्भिक अवस्था, अन्तिम अवस्था तु मौनमेव। यतोहि मुनिनः मौनमेव आचरन्ति। समाधिपर्यन्तं यदा गच्छन्ति तदा मौनमाध्यमेन एव सर्वं सिद्ध्यति। तदा वाणी उच्चैः हसति। तदा विष्णुः पृच्छति, अरे भवती किमर्थं हसति इति, कः एतादृशः विषयः? तदा वाणी वदति यत् मौनेन स्वस्य श्रेष्ठत्वं प्रतिपादयितुं मम आश्रयः स्वीकृतः। यत् मम आश्रयं स्वीकृत्य एव स्वस्य श्रेष्ठत्वं प्रतिपादयति। यथा मौनस्य स्थितिः अस्ति, तादृशी स्थितिः सम्प्रति संस्कृतकक्षायाः अस्ति। यत् वयं संस्कृतं पाठयितुं, संस्कृतस्य महत्त्वं प्रतिपादयितुम् अन्यभाषायाः आश्रयं स्वीकुर्मः। संस्कृतकक्षायाः वा स्थितिः एतादृशी सम्प्रति वर्तते। तत्र बहवः विषयाः चिन्तनीयाः सन्ति। यत् वयं संस्कृतकक्षायाः वर्तमानस्थितिविषये आरम्भे चर्चयामः, अनन्तरं शनि वयं विषयस्य विस्तारं कुर्मः। तत् सम्प्रति मातृभाषामाध्यमेन शिक्षणस्य प्राधान्यं वर्तते। NCA 2005 नेशनल करिकुलम फ्रेमवर्क 2005 तत्र अपि वर्णनम् अस्ति यत् मातृभाषामाध्यमेन शिक्षणं स्यात्। अपि च तत्र कक्षायां बहुभाषिकताया वर्तते। प्रायः केन्द्रीयविद्यालयेषु तथा स्थितिः भवति यत् कश्चन छात्रः बङ्गाली, कश्चन छात्रः उडिया, कश्चन छात्रः हिन्दीभाषीयः, कश्चन तमिळ्भाषीयः, भिन्न गुर्जरभाषीयः वा भिन्नभाषाभाषिणः छात्राः कक्षायां भवन्ति। यदि एकस्याः भाषायाः अपि छात्राः कक्षायां भवन्ति तर्हि तेषां पृष्ठभूमिः भिन्ना। यतोहि कश्चन छात्रः शिक्षकस्य पुत्रः अस्ति, अतः तस्य भाषा शब्दावली भिन्ना। कश्चन छात्रः कस्यचित् कर्मकरस्य पुत्रः, तस्य भाषा शब्दभण्डारः भिन्नः। अतः बैकग्राउंड आधारेण, पृष्ठभूमि आधारेण छात्राणाम् एकस्याः भाषायाः छात्राः सन्ति चेदपि तेषां शब्दावली, शब्दभण्डारः भिन्नः भवति। तो तथा कक्षायां पुनश्च छात्राणां प्रेशर् भवति यत् न संस्कृतेन पाठनं न भवेत्, अस्माकं तु मातृभाषया एव पाठनं भवेत्। अतः प्रायः संस्कृतकक्षायां मातृभाषा माध्यमेन पाठनं प्रचलति। तथा नास्ति संस्कृतेन शिक्षकाः न पाठयन्ति, बहवः उत्तमाः शिक्षकाः पाठयन्ति अपि, किन्तु अधिकांशजनाः 90% जनाः अहं मन्ये
यत् स्वमातृभाषया एव संस्कृतकक्षायाः सञ्चालनं कुर्वन्ति। केवलं विषयस्य अध्यापनमेव न, तथा छात्र शिक्षकस्य संवादः यदा भवति तदापि अन्या भाषा भवति। छात्र शिक्षक लेखनं क्वचित् तु परीक्षायाः माध्यममपि हिंदी भाषा वा स्वप्रान्तीय भाषा भवति। परीक्षा माध्यममपि बहुत्र संस्कृतं नास्ति। संस्कृतं पठ्यते किन्तु अन्य भाषा माध्यमेन, संस्कृतं लिख्यते किन्तु अन्य भाषा माध्यमेन, संस्कृतेन परीक्षा लेखनं संस्कृतेन उपाधि प्राप्तव्या किन्तु अन्य भाषा माध्यमेन, तथा स्थितिः भवति। इत्युक्ते सम्प्रति संस्कृत कक्षा अस्ति किन्तु तत्र संस्कृतं नास्ति। संस्कृत पाठशाला अस्ति किन्तु तत्र संस्कृतं न भवति। महाविद्यालयेषु संस्कृत विभागाः सन्ति किन्तु तत्र संस्कृत भाषा नास्ति। संस्कृत महाविद्यालयाः अपि सन्ति किन्तु तत्रापि प्रायः संस्कृत भाषा न दृश्यते। इतोपि संस्कृतस्य 17 संस्कृत विश्वविद्यालयाः सन्ति, तत्रापि संस्कृतस्य अन्वेषणं करणीयं भवति। कस्मिंश्चित् कोणे एकः द्वौ वा संस्कृतेन चर्चारतौ भवतः। अतः एतादृशी स्थितिः सम्प्रति संस्कृत शिक्षणे संस्कृत कक्षायाम् अस्ति, यत् संस्कृतस्य सर्वम् अस्ति किन्तु तत्र भाषारूपेण संस्कृतं नास्ति, माध्यमरूपेण स्वप्रान्तभाषा। क्वचित् उच्यते न तस्मिन् विश्वविद्यालये संस्कृतेनैव चर्चा भवति, मित्राः वदन्ति किन्तु तत्रापि संस्कृतप्रेमकारणात् संस्कृतेन चर्चा भवति इति न। तत्र भिन्न भिन्न प्रान्तीयाः जनाः, तेषां माध्यमभाषा अन्या नास्ति, आङ्ग्लभाषया सम्भाषणं कर्तव्यम् उत संस्कृतभाषया, अतः अन्यः विकल्पः नास्ति, अतः तस्मिन् विश्वविद्यालये संस्कृतेनैव चर्चा भवति। तथापि स्थितिः अस्माभिः दृश्यते। इत्युक्ते संस्कृतस्य विकासस्य मूलकेन्द्रं यत् अस्ति तत्रैव भाषारूपेण संस्कृतं नास्ति, विषयरूपेण वर्तते। संस्कृतं माध्यमेन न पाठयामः, संस्कृतं भाषारूपेण वयं न पाठयामः, संस्कृतं वयं पाठयामः विषयरूपेण। कथमिति तद् वयं चिन्तयामः। तर्हि अधुना वयं अत्र एतादृशः विषयः चिन्तनाय उपस्थापितः। किमर्थं? यतोहि संस्कृत अध्यापकानाम् एव उत्तरदायित्वं यत् संस्कृतकक्षायां पुनः संस्कृतस्य आनयनं स्यात्, संस्कृतकक्षायां पुनः संस्कृतमाध्यमेन अध्ययन अध्यापन शिक्षणाधिगम परम्परायाः आरम्भः स्यात्। तथा संस्कृतं भवेत् चेत् वयम् अग्रे किमपि कर्तुं शक्नुमः। पुनः यदि एवं चिन्तयामः तर्हि भिन्न भिन्न विषयाः आगच्छन्ति। शिक्षकानां समीपे अपि कारणानि सन्ति, तथा न, ते वदन्ति भिन्न भिन्न कारणानि। यथा केचन वदन्ति तत् छात्राः केवलम् अङ्कान् प्राप्तुमेव संस्कृतं स्वीकुर्वन्ति, यत् संस्कृतं स्वीकुर्मश्चेत् अधिकाः अङ्काः मिलन्ति, स्कोरिङ्ग् सब्जेक्ट् अस्ति संस्कृतम्, अतः संस्कृतं पठन्ति, तेषां संस्कृते रुचिः नास्ति, केवलं स्कोर् कर्तुम् आगच्छन्ति। केचन अन्ये अध्यापकाः भवन्ति यत् संस्कृतभाषायाः कृते विद्यालये केवलं कालांशत्रयमेव, अन्यभाषायाः कृते 6 कालांशाः 5 कालांशाः वा, 3 कालांशेषु किं शक्यते? यत् पाठ्यक्रमः अस्ति तस्यैव पूर्तिः न शक्यते। अन्ये केचन वदन्ति अरे छात्रेभ्यः गृहपाठः दीयते, होम्वर्क् दीयते, तस्य अवलोकने एव अस्माकं सर्वः समयः गच्छति, पुनः अन्यत् किमपि कर्तुं समयः एव न भवति। केचन वदन्ति कक्षायां बहवः छात्राः भवन्ति, एकैकस्य मौखिक अभ्यासः संस्कृतभाषा माध्यमेन कथं वा शक्यं, स च विकल्प तथा व्याजः अपि अस्ति। केचन वदन्ति न विद्यालयस्य वा शिक्षा विभागस्य निर्देशः भवति, प्रतिमासं कियान् भागः समापनीयः पाठ्यक्रमस्य, तावान् भागः अस्माभिः समापनीयः एव। यदि वयं संस्कृतेन पाठनं कुर्मश्चेत् तथा समये अस्माकं पाठ्यक्रमस्य समाप्तिः न शक्यते। तथा बहवः विषयाः शिक्षकाणां समीपे सन्ति, येषां कारणेन ते संस्कृतेन पाठयितुं न उत्सहन्ते, संस्कृतेन पाठयितुं तेषाम् इच्छा न भवति। किन्तु एताः समस्याः तु सन्ति, किन्तु प्रत्येकं समस्यायाः समाधानमपि शक्यते, विकल्पः शक्यते। यदि अस्माकं दृढ इच्छाशक्तिः अस्ति तर्हि एतेषां सर्वेषां विकल्पाः किं? यदि कालांशत्रयम् अस्ति चेत् 3 कालांशेषु यावत् पाठ्यते तत् संस्कृतेन न शक्यते,
यः विषयः किं संस्कृतमाध्यमेन पाठनेन पाठ्यक्रमस्य सम्पूर्तिः न जायते इति कथम्? किं वयं संस्कृतकक्षा अतिरिक्तं प्रयोगशालायां संस्कृतस्य कार्यं कारयितुं न शक्नुमः वा? सम्प्रति भाषाप्रयोगशालायाः व्यवस्था बहुत्र भवति। संस्कृतभाषाप्रयोगशालायाः कृते संस्कृत साफ्ट्वेर् अपि विद्यते। यदा केचन वदन्ति न यत् समयः न भवति यत् प्रत्येकस्य छात्रस्य मौखिक अभ्यासः भवेत्, तर्हि प्रत्येकस्य छात्रस्य मौखिक अभ्यासाय वयं भाषाप्रयोगशालायाः प्रयोगं कर्तुं शक्नुमः। तत् सत्यमपि एवं नास्ति। यदि कक्षायां 35 छात्राः सन्ति, 45 छात्राः सन्ति, 45 निमेषात्मकः अस्माकं कालांशः, तत्र शिक्षकः एव विषयम् उपस्थापयति, सस्वरवाचनं करोति, आदर्शवाचनं करोति, प्रश्नोत्तरं वदति, पाठस्य व्याख्यां करोति। 45 निमेषेषु 40 निमेषाः तु तत्रैव गच्छन्ति। 5 निमेषेषु यदि सः पृच्छति अपि चेत् एकः निमेषः अपि एकस्य छात्रस्य कृते न मिलेत्। अतः संस्कृतकक्षायां संस्कृत वक्तुं छात्राणां कृते अवसरः नास्ति इति तु सत्यं, किन्तु वयं स्वस्य पाठनशैल्यां परिवर्तनं कृत्वा, कथं परिवर्तनं शक्यते तदहम् अग्रे वक्ष्यामि। तत् पाठनशैल्यां परिवर्तनं कृत्वा वयं तस्याः समस्यायाः अपि समाधानं कर्तुं शक्नुमः। तदर्थं प्रप्रथमम् आवश्यकमस्ति यत् संस्कृतं वयं विषयत्वेन न पाठयामः, संस्कृतं वयं भाषारूपेण पाठयामः। यदि भाषारूपेण संस्कृतं पाठ्यते तर्हि तु एक क्षणम्, अहं तद् स्क्रीन् शेर् कुर्वन् अस्मि। कदाचित् इदानीं दृश्यते यत् मया शेर् कृतमस्ति? दृश्यते? दृश्यते दृश्यते धन्यवादः। दृश्यते। तद्वयम् अत्र पश्यामः यत् विषयपाठः भाषापाठः तद्विधा विषयः। तथा यदा संस्कृतं विषयत्वेन पाठयामः चेत् अस्माकं लक्ष्यं भवति साहित्य अध्ययनं। तत्र यः विषयवस्तुः अस्ति तद् पठेत्। किन्तु यदि भाषारूपेण पाठयामः चेत् अस्माकं लक्ष्यं भवति भाषया व्यवहारः, छात्रस्य व्यवहारे संस्कृतम् आगच्छेत्। यदा वयं विषयरूपेण पाठयामः चेत् विषये तत्र कः विषयः सन्निहितः तस्य अवगमनं भवेत् इत्येव अस्माकं चिन्तनं। किन्तु भाषारूपेण अभिव्यक्तेः प्राधान्यम्, अर्थस्य स्मृतौ स्थापनम्, अधिकाधिकं रटनं कुर्यात्, यः अर्थः जानीयात्। किन्तु भाषारूपेण न, यः शब्दः तस्मिन् पाठे अस्ति, ये शब्दाः सन्ति तेषां सर्वेषां शब्दानां प्रयोगं कर्तुं सः शक्नुयात्, प्रयोगाभ्यासः तस्य स्यात् इति अस्माकं प्राधान्यं भवति। विषयपाठे वयं व्याख्यानमाध्यमेन पाठयामः, भाषापाठे संवादमाध्यमेन पाठयामः। विषयपाठे आरम्भे एव शुद्धता विषये आग्रहः, न अशुद्धमस्ति तथा न शुद्धं करोतु। किन्तु भाषारूपेण पाठयामः चेत् आरम्भे शुद्धताम् अशुद्धतां वा न चिन्तयामः। अस्माकं चिन्ता भवति पूर्वं धारा प्रवाहिता आगच्छेत्, क्रमेण शुद्धता अपि आगमिष्यति। शुद्धता विषये अस्माकम् आग्रहः नास्ति इति न, शुद्धता अपि आवश्यकी, किन्तु शुद्धतायाः क्रमः भिन्नः। प्रथमचरणे न, द्वितीयचरणे शुद्धतायाम् अस्माकं बलं। यदि भाषारूपेण पाठयामः, विषयबोधने वयं नियमविवरणेन पाठयामः, इत्युक्ते निगमनात्मक विधिना वयं पाठयामः। किन्तु भाषारूपेण उदाहरणानां माध्यमेन पाठयामः, इत्युक्ते आगमनविधिना, इंडक्टिव मेथड द्वारा वयं पाठयामः। अत्र शिक्षककेन्द्रित्वं भवति, इत्युक्ते साहित्यिकवाक्यानाम् अभ्यासः, तत्र दैनन्दिन उपयोगी वाक्यानाम् अभ्यासः। अत्र शिक्षककेन्द्रित्वं, तत्र छात्रकेन्द्रित्वं, छात्रस्य प्राधान्यं भवति। अत्र अनुवादेन पाठ्यते, तत्र संस्कृतेन पाठ्यते। अत्र बोधनम् आवश्यकं, तत्र अभ्यासः आवश्यकं। विषयरूपेण शिक्षकः एव कर्ता, शिक्षकः एव कक्षायां सर्वं करोति, किन्तु भाषारूपेण यदि चिन्तयामश्चेत् तत्र छात्रः कर्ता, छात्रः एव सर्वं करोति चेत् तथा अस्माकं विषयरूपेण पाठनं, भाषारूपेण पाठनम् आवश्यकमस्ति। भाषारूपेण पाठनं, भाषारूपेण पाठने यः पाठ्यक्रमः अस्ति, यत् पाठ्यवस्तु अस्ति, तस्यैव प्रयोगः साधनत्वेन कर्तव्यम्। एवं नास्ति भाषां पाठनं करणीयं चेत् केवलं 10 दिवसीय सम्भाषणशिबिरस्य बिन्दूनामेव पाठनं भाषापाठनं, न,
तदपि आरम्भिकस्तरे स्यात् यदि अस्माकं कृते समयः अस्ति चेत् तदपि कर्तुं शक्यते, किन्तु तदर्थं समयः नास्ति चेत् यत् पाठ्यपुस्तके पाठः वर्तते, यः पाठः पाठ्यपुस्तके अस्ति तस्यैव पाठस्य मध्ये ये अंशाः आगच्छन्ति तेषाम् अंशानां तया रीत्या तया पद्धत्या पाठनम् अस्माभिः करणीयम् इति। इत्युक्ते अस्माकं पाठ्यपुस्तकस्य क्रमः अपि तथैव अस्ति। षष्ठीकक्षायाम् आरम्भशब्दानां परिचयः एव सः एषः इत्यस्यैव परिचयः, अतः तस्यैव पाठनं तेन क्रमेण अस्माभिः कर्तुं कारयितुं च शक्यते, तत्र नास्ति सन्देहः। अतः पृथक्तया शिबिरचालनं भवेत् इति न, पाठ्यक्रमे विद्यमानानाम् अंशानाम् एव पाठनं तया रीत्या संस्कृतमाध्यमेन स्यात् चेत् पूर्वगणिता समस्याः याः सन्ति तासु समस्यासु कासाञ्चन परिहारः शक्यते, किन्तु तदर्थम् अस्माकं दृढ इच्छाशक्तिः आवश्यकी वर्तते। तत् सत्यं यत् छात्राः अङ्ककारणात् आगच्छन्ति तत्र सत्यं नास्ति, किन्तु अधिकाधिक छात्राः अङ्ककारणात् आगच्छन्ति। कति छात्राः शिक्षकस्य पाठनशैली कारणात् संस्कृतं स्वीकुर्वन्ति, कति छात्राः संस्कृते विद्यमान ज्ञान ग्रहणाय संस्कृत विषये स्वीकुर्वन्ति, कति छात्राः विषयस्य आकर्षणकारणात् शिक्षकस्य आकर्षणकारणात् वा संस्कृतं स्वीकुर्वन्ति, तेषां संख्या न्यूना एव। प्राधान्यम् अस्ति चेत् अङ्ककारणात् संस्कृतस्वीकरणस्य, इत्युक्ते तत्र प्राधान्यम् अस्ति इत्युक्ते अस्माभिः क्वचित् अस्मासु परिष्कारः करणीयः, यत्र परिष्कारस्य आवश्यकता अस्ति तत्र अस्माभिः आत्मावलोकनं करणीयं। किमर्थम् अहं संस्कृतशिक्षकः, मम कारणात् कश्चन छात्रः संस्कृतं न स्वीकरोति, अहं संस्कृतशिक्षकः अस्ति तथा भवेत्, संस्कृतशिक्षकः सः अस्ति चेत् अहमपि तदेव पठिष्यामि, तथा स्थितिः विद्यालये भवेत्, तदर्थम् अस्माभिः प्रयत्नः करणीयः। तथा स्थितिः चेत् संस्कृतमाध्यमेन यदि कक्षा भवति चेत् तत् सम्पाठनम् उत्तमपाठनं, संस्कृतमाध्यमेन न यदि अन्यभाषामाध्यमेन शिक्षा भवति चेत् तत्र सम्पाठनं नास्ति। यथा वयं पश्यामः एक क्षणम्, अत्र यदि सम्पाठनं नाम संस्कृत भाषया पाठनं सम्पाठनं, अन्य भाषया पाठनं चेत् अपाठनम् इत्येव वक्तुं शक्यते। सम्पाठनं सम्मिश्रविधिना पाठनं, अपाठनम् अनुवादविधिना पाठनं, सम्पाठनं सम्प्रेषणसामर्थ्यकेन्द्रितम्, अपाठनम् अवगमनसामर्थ्यकेन्द्रितं, सम्पाठनं सन्दर्भेषु वाक्यानाम् उपस्थापनम्, अपाठनम् असम्बद्धवाक्यानाम् उपस्थापनम्, सम्पाठनं सम्भाषणं माध्यमं लक्ष्यं च, अपाठनम् अनुवादः माध्यमं लक्ष्यं च। अनुवादेन तु अस्माकं बहु हानिः कृता अस्ति। वयं जानीमः यदा आङ्ग्लजनाः अस्माकं देशे आगतवन्तः, ईस्ट् इण्डिया कम्पनी वा ब्रिटिश् कालः यदा आसीत् तदा तैः अत्र आङ्ग्लभाषायां कार्यं कर्तुं जनाः इष्टाः, तैः इष्टाः यत् अत्रत्याः जनाः आङ्ग्लभाषायां कार्यं कर्तुं सिद्धाः स्युः, तथा तैः चिन्तितं, किन्तु जनाः अत्र न आसन्। अतः तस्मिन् समये सम्पूर्णविश्वे यः आङ्ग्लभाषापाठने अपि यः विधिः प्रचलितः आसीत् व्याकरण अनुवाद विधिः इति नाम, ट्रांसलेशन ग्रामर ट्रांसलेशन मेथड, एषः विधिः तस्मिन् समये प्रचलितः आसीत्। अतः भारते तेन विधिना एव आङ्ग्लभाषायाः अध्यापनं कारितवन्तः आङ्ग्लजनाः, ग्रामर ट्रांसलेशन मेथड। शनैः शनैः सम्पूर्णविश्वे फ्रांस् जर्मन् तत्रापि ग्रामर ट्रांसलेशन मेथड एव प्रयोगे भवति स्म। तेन आधारेण एव अस्माकं देशे अपि संस्कृतपाठने आङ्ग्लजनान् दृष्ट्वा ते आङ्ग्लजनाः आङ्ग्लभाषां तथा पाठयन्ति, वयमपि संस्कृतं तथा पाठयिष्यामः चेत् ग्रामर ट्रांसलेशन मेथड अस्माकं संस्कृतक्षेत्रे अपि आगता। किन्तु तत्र सर् रामकृष्ण गोपाल भाण्डारकर इत्यस्य नाम अपि भाण्डारकर विधिना अपि ज्ञायते।
पाठ्यपुस्तकविधि भाण्डारकरविधि इत्यपि उच्यते। आङ्ग्लजनैः तैः तेभ्यः सर् इति उपाधिः अपि दत्ता आसीत्। चेत् इदानीम् आङ्ग्लजनैः 1920 मध्ये एव 20वीं तस्मिन् समये एव ग्रामर् ट्रान्स्लेशन् विधि त्यक्तः। ते प्रत्यक्षविधिना आङ्ग्लभाषापाठने आगताः। अन्येषु देशेषु अपि फ्रेंच जर्मन आदि भाषासु अपि ग्रामर ट्रांसलेशन विधि त्यक्तः। विश्वे सर्वत्र सर्वासां भाषाणां शिक्षणे ग्रामर ट्रांसलेशन मेथड त्यक्तः। किन्तु अस्माकं दुर्भाग्यं यत् अद्यापि अधुनापि संस्कृतभाषायाः अध्ययनाध्यापने ग्रामर ट्रांसलेशन मेथड एव चलति। ते इदानीमपि वयं व्याकरणं पाठयामः, अनुवादं च पाठयामः। हिंदी भाषायाः संस्कृतानुवादः, गुर्जर भाषायाः संस्कृतानुवादः तथा कुर्मः। अथवा शब्दरूपं रटतु, भाषारूपं तत्र धातुरूपं रटतु, क्रियापदानां रटनं करोतु, सन्धिसमासस्य सूत्राणां रटनं करोतु। सामान्यविद्यालयाः शब्दरूपं धातुरूपं, अस्माकं प्राच्यविद्यालयाः पाठशालाः महाविद्यालयाः वा चेत् सूत्राणां रटनं, श्लोकानां रटनं केवलं रोट लर्निंग रटनाधारित अधिगमः एव सर्वत्र जायमानः अस्ति। पुनश्च अनुवादः एव ग्रामर ट्रांसलेशन मेथड विश्वे सर्वत्र त्यक्तं। सः विधिः सर्वैः त्यक्तः, किन्तु अस्माभिः न त्यक्तः। अतः प्रप्रथमम् अस्माभिः यदि संस्कृतकक्षा संस्कृतमाध्यमेन सञ्चालनीया, वास्तविकरूपेण संस्कृतकक्षा इति नाम सार्थकः स्यात् इति चिन्तयामः चेत् सः विधिः अस्माभिः त्यक्तव्यः। तर्हि सः त्यक्तव्यः, तर्हि कः विधिः स्यात्? तर्हि अस्माभिः प्रत्यक्षविधिः स्यात्, समाहारविधिः स्यात्। समाहारविधिः इत्युक्ते सर्वेषां विधीनां किञ्चित् समाहारः स्यात्। एवं नास्ति यत् केवलं वयं सदा तथैव कुर्मः। प्रत्यक्षस्य यत्र आवश्यकं तत्र प्रत्यक्षविधिः स्यात्, तत्र यत्र शिबिरविधिः आवश्यकः तत्र शिबिरविधेः प्रयोगः स्यात्। तत्र अन्य कश्चन उद्बोधनविधिः आवश्यकी चेत् उद्बोधनविधेः प्रयोगः स्यात्। तथा भिन्न भिन्न विधीनां समाहारं कृत्वा अस्माभिः संस्कृतकक्षायाः सञ्चालनं करणीयम्। तो समाहारविधिः स्यात्, किन्तु अनुवादः न स्यात्। अनुवादकारणात् संस्कृतस्य महती हानिः जाता अस्ति, जायमाना च अस्ति। संस्कृतं भाषात्वेन नास्ति चेत् ग्रामर ट्रांसलेशन मेथड कारणादेव नास्ति। अतः संस्कृतशिक्षकैः अस्माभिः सर्वप्रथमम् अस्माकं पाठने यदि परिष्कारः करणीयः चेत् ग्रामर ट्रांसलेशन मेथड त्यक्तव्यः, तस्य विधेः प्रयोगः न करणीयः चेत् वयं संस्कृतमाध्यमेन अस्माकं शिक्षणं कर्तुं शक्नुमः। अग्रे किञ्चित् वयं चिन्तयामः, चलामः। यदि वयं तथा कुर्मः तर्हि कथं पाठयामः, किं कुर्मः तद् विधेः त्यागः स्यात् चेत् तर्हि चिन्त्यते यत् सम्प्रति वयं यदा पाठनं कुर्मः, शिक्षणं कुर्मः, तर्हि शिक्षणस्य लक्ष्यं किं भवति? शिक्षणस्य लक्ष्यं भवति यत् छात्रस्य अधिगमः स्यात्। अधिगमः भिन्नः, अवगमः भिन्नः। तो छात्रस्य लर्निंग स्यात् इति टीचिंग इत्यस्य लक्ष्यं। केनचित् एकेन विदुषा उक्तमस्ति, तदेकवारं उदाहरणं स्मारयामि, यत् सः च चिन्तयति यथा आपणे गच्छामश्चेत् आपणिकः भवति विक्रेता। वयं किमपि यथा यूतकम् अस्ति, यूतकं क्रेतुं गच्छामः तर्हि यूतकं वा शाटिका वा क्रेतुं गच्छामः चेत् वयं भवामः क्रेतारूपेण। तो क्रेता विक्रेता द्वयोः सम्बन्धः। तथैव अस्माभिः चिन्तनीयं शिक्षकः छात्रः। शिक्षकः कः? शिक्षकः अस्ति विक्रेता, छात्रः अस्ति क्रेता। अच्छा, तर्हि क्रयणं विक्रयणम् इति क्रियाद्वयं। क्रेतुः क्रिया अस्ति क्रयणं, विक्रेतुः क्रिया अस्ति विक्रयणं। तर्हि शिक्षकस्य क्रिया अस्ति शिक्षणं, छात्रस्य क्रिया अस्ति अधिगमः इत्युक्ते क्रयणम्। अब चिन्तयन्तु, यदि वयम् आपणं गच्छामः यूतकं क्रेतुं वा शाटिकां क्रेतुम्, आपणिकः विक्रेता वा दर्शयति भगिनी बहु उत्तमा शाटिका अस्ति, भवत्याः उपरि बहु रोचते वा, उत्तमं यूतकम् अस्ति महोदय, भवतः उपरि बहु रोचते, भवान् क्रयणं करोतु। सः बहु वदति, बहु आग्रहं करोति, प्रयत्नं करोति। यदि वयं तत् न क्रीणीमः, एवमेव पुनः गच्छामः चेत् विक्रेतुः
विक्रय क्रिया संपन्ना वा न संपन्ना। यावत् क्रेता क्रयं न करोति तावत् विक्रेतुः विक्रयणं न भवति। तथैव यावत् छात्रस्य अधिगमः न जायते तावत् शिक्षकस्य शिक्षणं न जायते। यत् किमपि शिक्षकेण क्रियते तत् शिक्षणं नास्ति, तत् अन्यत् किमपि अस्ति। इत्युक्ते सः विक्रेतुः विक्रेतुं प्रयत्नं कृतवान् किन्तु विक्रयणं न जातं। तथैव शिक्षकः शिक्षितुं प्रयत्नं कृतवान् किन्तु शिक्षणं न कृतवान्, तस्य शिक्षणं न जातं। तथैव अस्माकं स्थितिः अस्ति यत् वयं बहु पाठयामः किन्तु अस्माकं छात्राः संस्कृतं वक्तुं समर्थाः न सन्ति। अहं मध्यप्रदेशे अस्मि, मध्यप्रदेशस्य उदाहरणं वदामि। अत्र 6ठी कक्षातः 10वी कक्षापर्यन्तं संस्कृतम् अनिवार्यमस्ति। अनिवार्यतया संस्कृतस्य अध्ययनं करणीयमस्ति किन्तु 5 वर्षाणि यावत् 6ठी तः 10वी पर्यन्तं 5 वर्षाणि यावत् छात्रः संस्कृतं पठति, 5 वाक्यानि अपि वक्तुं समर्थः न भवति। तर्हि 5 वर्षाणां को लाभः? तर्हि 5 वर्षाणि यावत् कक्षायां संस्कृतशिक्षकेण किं शिक्षणं कृतं? न कृतं। यदि शिक्षणं तेन करिष्यते ते छात्राः संस्कृतेन सम्भाषणशीलाः 5 वाक्यानि वक्तुं समर्थाः अभविष्यन्। किन्तु तथा स्थितिः नास्ति चेत् अस्माभिः यदि संस्कृतशिक्षकत्वेन शिक्षणं करणीयं तर्हि संस्कृतकक्षायां छात्राः संस्कृतसम्भाषणे समर्थाः स्युः, तथा अस्माभिः चिन्तनीयम्। तदर्थं वयं किं चिन्तयामः? किं पाठनीयं, कथं पाठनीयं, किमर्थं पाठनीयम् इति प्रश्नत्रयम् अस्माकं पुरतः आयान्ति। वयं किं पाठनीयम् इत्येव चिन्तयामः। प्रायः कथं पाठनीयम् इति केचन शिक्षकाः एव चिन्तयन्ति। किमर्थं पाठनीयम् इति तु बहवः न चिन्तयन्ति एव। किमर्थं पाठनीयं, को लाभः, किं पाठनीयम् इति वदतु। पाठ्यपुस्तकम् अस्ति, एषः पाठः अस्ति, पाठः पाठनीयः, वयं पाठं पाठयामः। तत् कथं पाठनीयम् इत्यपि न चिन्तयामः। केचन चिन्तयित्वा गच्छन्ति किन्तु एषः क्रमः सम्यक् नास्ति। क्रमः किं स्यात्? प्रप्रथमं किमर्थं पाठनीयं, किमर्थम् आरम्भे चिन्तनीयं। विषयज्ञानाय पाठ्यते, शास्त्रज्ञानाय पाठ्यते, सम्भाषणाय पाठ्यते, किमर्थं पाठ्यते? तो किमर्थम् इत्यस्य प्रश्नं पूर्वं चिन्तनीयं। यदा किमर्थम् इत्यस्य निश्चयः भवति तदा किम् इति आगच्छति। ओहो, एतद् अस्माकम् उद्देश्यमस्ति, एतस्य उद्देश्यस्य पूर्तये एषः पाठः आवश्यकः, तदा पाठः आगच्छति। तदनन्तरं अन्ते भवति कथं। यदा किमर्थम् इति निश्चयः पुनः किम् इति निश्चयः तदा वयं कथम् इत्यस्मिन् विषये चिन्तनं कुर्मः। अनेन क्रमेण अस्माभिः पाठनीयं। यदा वयं पाठयामः तदा भाषाकौशलक्रमः अपि अनुपालनीयः। प्रायः संस्कृतशिक्षकाः सर्वे वयं स्मः, जानीमः एव भाषाकौशलक्रमः श्रवणं, भाषणं, पठनं, अन्ते लेखनम्, एषः क्रमः अस्माकं स्यात्। भाषाकौशलानाम् अनुक्रमः स्यात्। एतेषु क्रमेषु अपि आरम्भे श्रवणसंस्कारः आवश्यकः। संस्कृतं न वदामः चेत् श्रवणसंस्कारः एव न भवति। श्रवणसंस्कारः यदि भवति तदा शनैः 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 उच्यते यत् कदाचित् छात्रः लक्षाधिकशब्दाः यदा छात्रैः श्रूयन्ते तदनन्तरं कश्चन एकः शब्दः तस्यां भाषायां छात्रस्य मुखात् निर्गच्छति इति मनोवैज्ञानिकाः वदन्ति, भाषावैज्ञानिकाः वदन्ति। भवान् यदि शिशुः अस्ति, शिशुः जन्मतः वा गर्भावस्थातः यदा प्रथमं वाक्यं वदति, प्रथमः शब्दः तस्य मुखात् निर्गच्छति, ततः पूर्वं लक्षाधिकशब्दाः तेन शिशुना श्रुतः, किन्तु लक्षशब्दान् श्रुत्वा एकः शब्दः तस्य मुखात् निर्गच्छति। तथा 6ठी कक्षायामपि यदि संस्कृतस्य आरम्भः तर्हि सर्वे छात्राः संस्कृतशिष्याः एव। यदा वयं बहु किमपि संस्कृतं वक्ष्यामः तदा ते एकं वा द्वयं वा वाक्यं वक्तुं समर्थाः भविष्यन्ति। किन्तु अस्माभिः धैर्यं न कर्तव्यं, धैर्यम् अस्माकं स्यादेव। अतः श्रवणसंस्कारः आरम्भे स्यात्। तदनन्तरं भाषणं, यदा श्रवणं भविष्यति, पर्याप्तं श्रवणं भविष्यति, भाषणं भविष्यत्येव। भाषणं भविष्यति चेत् तदनन्तरं वयं लिपिज्ञानं, अनन्तरं लिपिज्ञानं फिर लेखनं, पठनं, तत्सर्वं पठनं लेखनं तत्र आगच्छति। लिपि आधारितं श्रवणं भाषणं द्वयोः कृते लिपिज्ञानं न अनिवार्यं। लिपिं विनापि द्वयोः कौशलयोः अभ्यासः शक्यते, किन्तु पठनं लेखनम् एतदर्थं लिपिज्ञानमपि आवश्यकमस्ति। अतः अग्रिमचरणे वयम् एतस्मिन् विषये कक्षायां चिन्तयामः।
अत्र अधिकं विस्तारं न करोमि, वयं सर्वे जानीमः एव। किन्तु एकः विषयः इतोपि मम मनसि अस्ति, तत् वयं कक्षायां किं कुर्मः। प्रायः अस्माकं पारम्परिककक्षायां संस्कृतकक्षायां किं भवति इति चेत् संस्कृतशिक्षणस्य स्तरानुगुणं यदि वयं चिन्तयामः तो लोएस्ट लेवल अस्ति संस्कृतशिक्षणस्य रिमेम्बरिंग इत्युक्ते स्मरणात्मकं शिक्षणं, यत्र केवलं पठतु स्मरतु इति लोएस्ट लेवल अस्ति। ततोपि उपरि अस्ति अवबोधः, यद् स्मृतं यद् रटितं यद् पठितं तस्य अवबोधः स्यात्। अस्माकं कक्षायां प्रायः द्वयोः विषय अत्रैव स्मरणे अवबोधने च प्राधान्यं भवति, किन्तु ततोप्यकठिनम् अस्ति स्मरण अवबोधनस्य उपरि भवति अनुप्रयोगः। छात्रेण यत् किमपि पठितं तस्य प्रयोगः सः कर्तुं शक्नोति। केचन विरलाः शिक्षकाः अनुप्रयोगे अपि अवधानं यच्छन्ति, ततोपि उपरि वयं गच्छामः। अहम् एकं स्क्रीन् शेर् अत्र कर्तुं शक्यते। तो अत्र स्मरणम् अहं उक्तवान् लोएस्ट लेवल अस्ति। अवबोधः ततोप्युपरि गच्छामः चेत् अवबोधः भवति, ततोप्युपरि गच्छामः चेत् अनुप्रयोगः भवति। अनुप्रयोगात्मकं शिक्षणं विरलाः एव शिक्षकाः कुर्वन्ति। ततोप्युपरि विश्लेषणं, छात्रे विश्लेषणस्य सामर्थ्यम् आगच्छेत्, तथा अस्माकं संस्कृतकक्षायां शिक्षणं स्यात्। छात्रः पाठं दृष्ट्वा विश्लेषणं कर्तुं शक्नुयात्। अस्मिन् पाठे एते व्याकरणदृष्ट्या चिन्तयामश्चेत् अस्मिन् पाठे एते अंशाः सन्धियुक्तपदानि सन्ति, एते अंशाः तत्र समासशब्दाः सन्ति, एते अंशाः अव्ययशब्दाः सन्ति, एते शब्दाः अव्ययाः सन्ति, अव्ययरूपेण सन्ति, तथा विश्लेषणं कर्तुं तस्य सामर्थ्यं स्यात्। पुनश्च विश्लेषणं कृत्वा संश्लेषणमपि कर्तुं शक्नुयात्। व्याकरणदृष्ट्या न चेत् केवलं भाषादृष्ट्या यत् अत्र वाक्यम् एकवचनस्य क्रियापदं बहुवचनस्य क्रियापदं पृथक् पृथक् कर्तुं शक्नुयात्। पृथक् पृथक् कृत्वा तस्य केटेगरैजेशन् कर्तुं शक्नुयात्। तथा विश्लेषणस्य सामर्थ्यं केटेगरैजेशन् इत्यादि सर्वं तत्र वयं अल्पमेव ध्यानं दद्मः, तथा सामर्थ्यं न भवति। पुनश्च मूल्याङ्कनम् इतोपि उपरि छात्रः कस्यचित् विषयस्य उपरि स्वस्य जज्मेण्ट् स्वीकुर्यात्। इदानीं छात्राणां विषये वयं चिन्तयामः चेत् छात्रेषु तत् सामर्थ्यमेव न भवति, ते न जानन्ति एव यत् कस्मिन् विषये किं करणीयं। लघु लघु निर्णयेषु अपि लघु लघु विषयेषु अपि निर्णयः स्वीकरणीयः चेत् अन्येषां समीपे गच्छन्ति, तान् पृच्छन्ति। यदि मार्केट् गच्छन्ति चेत् किं वक्तव्यं, किं क्रेतव्यं, कति धनं दातव्यं न दातव्यम्, एतत् सर्वं ज्ञानम् इदानीं न भवति एव। किमर्थं न भवति? यतोहि अस्माकं शिक्षणपद्धतिः तथा नास्ति। अस्माकं शिक्षणपद्धतिः केवलं स्मरणम् अवबोधोपरि एव केन्द्रिता अस्ति। अतः मूल्याङ्कनं तत्रापि अस्माकं ध्यानम् अवधेयं वयं ध्यानं दद्मः यत् छात्रेषु मूल्याङ्कनस्य सामर्थ्यं भवेत्। और सर्वाधिक उपरि तत्र महत्त्वपूर्णः भवति तदस्ति सृजनं। क्रिएट सः कर्तुं शक्नुयात्, सः स्वयं स्वविचारणम् अभिव्यक्तिः कर्तुं शक्नुयात्, ब्लॉग लेखनं कर्तुं शक्नुयात्। वयं तथा गृहकार्यं दातुं शक्नुमः। भवान् किञ्चित् एकं संस्कृतेन ब्लॉग लिखतु, ब्लॉग मध्ये लेखनं करोतु। यदि उच्चकक्षायां 9वी 10वी कक्षायां छात्रः अस्ति चेत् स्वविचाराणाम् अस्मिन् विषये अभिव्यक्तिं करोतु, लिखितरूपेण करोतु, मौखिकरूपेण करोतु। अस्मिन् विषये किमपि भवान् स्वस्य क्रिएशन् क्रिएटिविटी तस्मिन् छात्रे डेवलप् स्यात्, तदर्थम् अस्माभिः कार्यं करणीयं। किन्तु अस्माकं प्रायः अवबोधने स्मरणे च एव कक्षा भवति। एतद् मूल्याङ्कनं, विश्लेषणं, सर्जनम्, अनुप्रयोगः अपि एतत् सर्वं वयं होम्वर्क् मध्ये दद्मः। यत् कठिनं कार्यमस्ति तद् गृहकार्यरूपेण दद्मः, यत् सरलं कार्यमस्ति तद् वयं कक्षायां कारयामः। तथा न अस्माभिः विपरीतं कारणीयं। चिन्तयन्तु एवम् अत्र दर्शयन् अस्मि। पारम्परिककक्षाधिगमे किमस्ति? छात्राः एकाकिना एव उच्चस्तरस्य कार्याणि गृहकार्यरूपेण काठिन्यम् अनुभवन्तः यथा कथञ्चित् सम्पादयन्ति, किन्तु शिक्षकः
सामान्य स्तरस्य विषयवस्तुनः परिचयं प्रयच्छति, स्मरणं कारयति, अवबोधश्च कारयति। एतस्य विपरीतं स्यात्। एकम् आधुनिक मेथड अस्ति फ्लिप्ड लर्निंग, फ्लिप्ड क्लासरूम इति नाम भवद्भिः श्रुतं स्यात्। फ्लिप्ड क्लासरूम, फ्लिप्ड इत्युक्ते विपरीतः, हिन्द्याम् उच्यते उल्टा, तो विपरीत। पारंपरिक कक्षाधिगमस्य यह पद्धति अस्ति तस्याः विपरीतं यदि कुर्मश्चेत् फ्लिप्ड कक्षाधिगमः स्यात्। फ्लिप्ड मध्ये किं करणीयं? फ्लिप्ड मध्ये कक्षायां यथा अवबोधः स्मरणस्य कार्यं यदस्ति तद् वयं होम्वर्क् रूपेण, गृहकार्यरूपेण दद्मः। यत् श्वः एषः विषयः पठ्यते, भवान् एतदेतद् स्मरणं कृत्वा आगच्छतु। तो गृहकार्यं भवेत् तस्य स्मरणं, गृहकार्यं भवेत् तस्य अर्थः। तदर्थं वयं ICT सम्प्रेषण इन्फर्मेशन् कम्युनिकेशन् टेक्नालजि इत्यस्य प्रयोगं कर्तुं शक्नुमः। वयं तत्र वीडियो प्रोवैड् कारयितुं शक्नुमः, आडियो प्रोवैड् कारयितुं शक्नुमः, किमपि मटीरियल् प्रेषयितुं शक्नुमः। तेन सह गृहे एव स्मरणम् अवबोधः इति द्वयोः स्तरयोः शिक्षणं कुर्यात्। यदा सः विद्यालये आगच्छेत्, कक्षायाम् आगच्छेत्, तदा अस्माभिः किं करणीयं? तदा अस्माभिः अनुप्रयोगस्य कार्यं करणीयं। विद्यालये अस्य समयः, कक्षायाः समयः अनुप्रयोगाय, कक्षायाः समयः विश्लेषणाय, कक्षायाः समयः मूल्याङ्कनाय, कक्षायाः समयः सर्जनात्मककार्याय। छात्रः कठिनं कार्यं शिक्षकस्य मार्गदर्शने कुर्यात्, सरलं कार्यं गृहे कुर्यात्। किन्तु वर्तमान संस्कृतकक्षायां छात्रः सरलं कार्यं कक्षायां करोति, कठिनं कार्यं गृहे करोति। अतः तत्र परिवर्तनम् आवश्यकं वर्तते। अस्माभिः फ्लिप्ड क्लास स्यात्, तत्र अस्माभिः विपर्ययः करणीयः। कक्षायां संस्कृतकक्षायाः विपर्ययः यदा भविष्यति तदा वयम् अग्रे गन्तुं शक्नुमः। तथा अस्माभिः चिन्तनीयं। किन्तु यदा वयं कक्षायां पाठयामः तदा अस्माकं संस्कृतं सरलं स्यात्। तत्र एवं न यत् कक्षापाठनावसरे वयं कठिनं संस्कृतं वदामः। यदि कठिनं संस्कृतम् उच्यते चेत् छात्रस्य अवगमने काठिन्यं भविष्यत्येव। तर्हि किमर्थं सरलं संस्कृतं? केचन वदन्ति यदि संस्कृते तु बहु सुन्दराणि लालित्यपदानि सन्ति, युक्तपदावली अस्ति संस्कृतस्य, किमर्थं वयम् अस्ति एव वदामः, वर्तते, विद्यते, तथा शब्दानां प्रयोगं किमर्थं न कुर्मः? तर्हि एवं नास्ति कठिनसंस्कृतस्य प्रयोगः न करणीयः, किन्तु अहम् उक्तवान् क्रमेण, सोपानक्रमेण, चरणबद्धरीत्या आरम्भिकस्तरे सरलसंस्कृतमेव, सरलमानकसंस्कृतस्य एव प्रयोगः अस्माभिः करणीयः। तेन किं भविष्यति? तेन जनमानसे संस्कृतं सरलम् इति भावनिर्माणं भविष्यति। वर्तमाने जनमानसस्य भावः अस्ति यत् संस्कृतं कठिनं, तस्य भावस्य निस्सारणाय संस्कृतशिक्षकेण सरलसंस्कृतं वक्तव्यम्। छात्रेषु अपि आत्मविश्वासः आगमिष्यति, ओहो अति सरलम् अस्ति, अहं तु वक्तुं शक्नोमि, अहं संस्कृतभाषायाम् अभ्यासं कर्तुं शक्नोमि, कथं न शक्नोमि? यदा एषः वक्तुं शक्नोति चेत् अहमपि वक्तुं शक्नोमि, तथा भावः छात्रेषु आगमिष्यति। सरलं संस्कृतं भविष्यति चेत् समाजे संस्कृतस्य स्वीकार्यता भविष्यति। लघु लघु कार्येषु जनाः संस्कृतस्य प्रयोगं करिष्यन्ति। इदानीम् अहं संस्कृतेन चलच्चित्राणि आगच्छन्तः सन्ति, संस्कृतेन विज्ञापनानि आगच्छन्तः सन्ति, संस्कृतगीतानि फिल्मी गीतानां संस्कृतानुवादः। इदानीम् एकः छात्रः अस्ति, सः तु बहु सम्यक् गायनं करोति, सः संस्कृतगीतानि हिंदी फिल्म गीतानां गायनं करोति, अर्धं वाक्यं संस्कृतम् अर्धं वाक्यं हिंदी, तथा तस्य गायनम् अस्ति। इत्युक्ते किञ्चिदपि संस्कृतं न जानन्ति, ते अपि तस्य अनुगायनं कृत्वा प्रत्येकस्मिन् पङ्क्तौ एकः शब्दद्वयं वा तेषामपि प्रयोगे आगच्छति। तथापि जनाः भिन्नभिन्ननवाचाराः कुर्वन्तः सन्ति। अतः समाजे संस्कृतस्य स्वीकार्यता वर्धनं स्यात् इति अस्माकं दायित्वं। तदर्थं सरलं संस्कृतं स्यात्। संस्कृतभाषया एव पाठनं करणीयम्, अतः संस्कृतं सरलं स्यात्। विद्यालयानां संस्कृतपाठ्यपुस्तकानां परिवर्तनं कारणीयम्, अतः संस्कृतं सरलं स्यात्। प्राशासनिकभाषारूपेण यदि संस्कृतस्य प्रयोगः आवश्यकः, इदानीं संस्कृतविश्वविद्यालयेषु अपि प्राशासनिकं कार्यं
प्रान्तीयभाषायाम् आङ्ग्लभाषायां हिन्दीभाषायां वा भवति। अन्यत्र किं मम विश्वविद्यालये अपि यदि मुख्यालयतः पत्रम् आगच्छति आङ्ग्लभाषया आगच्छति। अहं सोमनाथ संस्कृत विश्वविद्यालये अस्मि, ततः पत्रम् आगच्छति गुर्जर भाषायाम् आगच्छति। संस्कृत विश्वविद्यालयेषु अपि प्रशासनिकव्यवहारः संस्कृते नास्ति। किमर्थं? तेषां सर्वेषां कार्याणां मूलं तु कक्षा एव। कक्षायां यदि ते छात्राः अग्रे एतत् सर्वं कार्यम् अद्य भविष्यति इति न, यदि वयं कक्षायां संस्कृतकक्षायां सम्प्रति सम्यक् रूपेण छात्राणां मनसि संस्कृतस्य प्रयोगाय आत्मविश्वासस्य जागरणं कर्तुं समर्थाः भविष्यामः चेत् ते यस्मिन् क्षेत्रे अपि गच्छन्ति तस्मिन् क्षेत्रे संस्कृतस्य प्रयोगाय परिवर्तनं करिष्यन्ति इति। अतः तेषां सर्वेषां मूलं तु संस्कृतकक्षा एव। यथा वयं वदामः यत् राष्ट्रस्य विकासः विद्यालये भवति, विद्यालये राष्ट्रस्य निर्माणं जायमानम् अस्ति, राष्ट्रनिर्माणं विद्यालये भवति, तथैव वयं वक्तुं शक्नुमः यदि संस्कृतस्य भविष्यं संस्कृतकक्षायाम् अस्ति, यथा राष्ट्रस्य भविष्यं विद्यालये अस्ति, संस्कृतस्य भविष्यं संस्कृतकक्षायाम् अस्ति। अतः संस्कृतकक्षायाः सञ्चालनस्य उत्तरदायित्वम् अस्माकं हस्ते अस्ति, इत्युक्ते संस्कृतस्य भविष्यम् अस्माकं हस्ते अस्ति। वयं संस्कृतशिक्षकाः संस्कृतस्य भविष्यनिर्माणं करिष्यामः। वयं यदि अस्माकं कक्षायां तथा छात्राणां निर्माणं करिष्यामः संस्कृतस्य भविष्यं सम्यक् एव। तदर्थं भिन्नं किमपि न करणीयं। शिक्षकस्य कार्यं संस्कृत अनुरागी संस्कृत भाषा दक्षस्य छात्रस्य निर्माणं। यदि तादृशस्य छात्रस्य निर्माणं शक्यते सः छात्रः सर्वं करिष्यति। अस्माभिः एव सर्वं करणीयम् इति न, अस्माभिः केवलं छात्रनिर्माणं करणीयं, संस्कृतनिष्ठछात्रस्य निर्माणं करणीयं। सः संस्कृतनिष्ठछात्रः अग्रे गत्वा कस्मिन्नपि क्षेत्रे गच्छेत्, सर्वे संस्कृतशिक्षकाः भवेयुः इति न। सः IIT मध्ये गच्छेत्, IIM मध्ये वा गच्छेत्, तत्र गत्वा अपि सः संस्कृताय किमपि परिवर्तनम् आनयिष्यति। तथा अस्माकं चिन्तनं स्यात्, तथा अस्माभिः संस्कृतशिक्षणाय कार्यं करणीयं, चिन्तनीयं च। इतोपि वयं बहवः विषयाः सन्ति चर्चयितुम्। एकं लघुवंशम् इतोपि वदामि, पाठनसमये अस्माभिः ध्यातव्यं यत् ZPD इति भवद्भिः श्रुतं स्यात्। ZPD इति जोन् ऑफ प्रॉक्सिमल डेवलपमेंट इति शब्दः अस्ति। संभावित विकासस्य क्षेत्रम् इति वक्तुं शक्यते। तो संभावित विकासस्य क्षेत्रं किम् इत्युक्ते छात्रः त्रिधा छात्रस्य क्षमतायाः वयं त्रिधा आकलनं कुर्मः। प्रथमं ZPD मध्ये प्रथमम् अस्ति छात्रः स्वयं कर्तुं शक्नोति। इत्युक्ते कोऽपि छात्रस्य साहाय्यं न कुर्यात् चेदपि छात्रः तस्मिन् कार्ये तस्मिन् कर्मणि तथा संस्कृतभाषायाः प्रयोगे समर्थः अस्ति। इत्युक्ते सः प्रथमः स्तरः। द्वितीयः स्तरः अस्ति ZPD मध्ये यत् छात्र एकाकी कर्तुं न शक्नोति। यदि छात्रेण सह शिक्षकः वा सहयोगी कश्चन भवति तदा सः तस्य कार्यस्य सम्पादनं कर्तुं समर्थः भविष्यति। प्रथमः स्तरः आसीत् छात्रः एकाकी कर्तुं समर्थः। द्वितीयः स्तरः एकाकी समर्थः न, केनचित् साहाय्येन कर्तुं समर्थः। तृतीयः स्तरः अस्ति यदि साहाय्यं प्राप्यते चेदपि न कर्तुं शक्नोति। तर्हि अस्माभिः यदि छात्रस्य विकासस्य विषये चिन्तनं क्रियते तदा अस्माभिः कार्याणि कीदृशानि दातव्यानि? प्रथमस्तरस्य कार्याणि गृहस्य कृते दातव्यानि, यत् स्वयं कर्तुं शक्नोति। द्वितीयस्तरस्य कार्यं कक्षायां कार्यम्। अस्माकं ध्यानं द्वितीयस्तरस्य स्यात्। यः द्वितीयस्तरः अस्ति प्रत्येकं छात्रस्य द्वितीयस्तरः भिन्नः। सः द्वितीयस्तरः यः अस्ति तस्य एव स्तरस्य आधारे सः एव स्तरः जोन् ऑफ प्रॉक्सिमल डेवलपमेंट इति संज्ञानवादी मनोविज्ञानिनः वदन्ति ZPD। तो अस्माभिः शिक्षकेण संस्कृतशिक्षकेण अपि संस्कृतभाषाविकासाय प्रत्येकं छात्रस्य जोन् ऑफ प्रॉक्सिमल डेवलपमेंट किम् अस्ति, ZPD किम् अस्ति इति परिचेतव्यः। तस्मिन् क्षेत्रे तस्य छात्रस्य उपरि कार्यं करणीयम्। तथा यदि वयं करिष्यामः चेत् साफल्यम् अवश्यं भविष्यति। अन्ते एतत् सर्वं संस्कृतशिक्षकेण करणीयं। संस्कृतशिक्षकाः कीदृशाः भवन्ति, वयमपि कीदृशाः भवितुं शक्नुमः, एकम् उदाहरणं दत्त्वा अहं समापयिष्यामि। तत् काश्याः उदाहरणमस्ति। वयं सर्वे जानीमः काशी अतीव
ज्ञान नगरी, संपूर्ण विश्वस्य ज्ञान नगरी अस्ति काशी। तो काश्याम् एकः एके संस्कृतस्य एकः विद्वान् आसीत्, महामहोपाध्याय सदाशिव शास्त्री मुसलगांवकर इति नाम, बहु पूर्वं ते आसन्। सदाशिव शास्त्री मुसलगांवकर महामहोपाध्यायाः ते आसन्। ते स्वीयं पुत्रात् वचनं स्वीकृतवन्तः। तेषां पुत्रस्य नाम आसीत्, सः अपि महामहोपाध्याय गजानन शास्त्री मुसलगांवकर। तो ते स्वीयं पुत्रात् वचनं स्वीकृतवान् आसीत्, स्वीकृतवन्तः यत् जीवने कोऽपि विद्यार्थी आगच्छति चेत् अन्यानि सर्वाणि कार्याणि परित्यज्य भवान् तं छात्रं पाठयिष्यति, पाठनाय धनं न स्वीकरिष्यति, एकं पणमपि न स्वीकरिष्यति। एतत् वचनं सदाशिव शास्त्री मुसलगांवकर जी स्वपुत्रात् स्वीकृतवान्। गजानन शास्त्री, महामहोपाध्याय गजानन शास्त्री मुसलगांवकर महोदयाः 95तमे वर्षीयाः यदा आसन् तदापि प्रतिदिनं पाठयन्ति स्म। तेषाम् आसीत् कोऽपि आगच्छति यदि कस्य गृहे छात्रः, तर्हि सः एवं न पृच्छति स्म कुतः आगतः, किं नाम। यदा आगच्छति तस्य प्रथमः प्रश्नः भवति स्म, किं पठिष्यति। तो छात्रः यद् वदति तद् पाठयति। तथापि तस्य बन्धनं न आसीत् यदहम् एनमेव ग्रन्थं पाठयिष्यामि, अहं व्याकरणमेव पठिष्यामि, अहं साहित्यमेव पठिष्यामि, न, तथापि बन्धनं नास्ति। यत् किमपि छात्रः वदति तत् पाठयति। सः चिन्तयति अनेन व्याजेन ममापि अभ्यासः जातः। तथा गजानन शास्त्री मुसलगांवकर महोदयस्य स्थितिः। शनैः यदा वृद्धः जातः तदापि, यदा सेवायाम् आसीत् तदा तु प्रातःकाले सायङ्काले च महाविद्यालयस्य समयं परित्यज्य पाठयति स्म। अनन्तरं यदा सेवानिवृत्तः जातः तदा आदिनं पाठयति स्म। यदा 90 वर्षीयः जातः तदा यदा सः मध्याह्ने विश्रान्तिं स्वीकरोति स्म, कश्चन छात्रः आगच्छति, तस्य पुत्री निवारयति, न इदानीं भवान् अत्र उपविशतु, महोदय विश्रान्तिं स्वीकरोति, यदा उत्तिष्ठति तदा। सः न जाने तस्य कथं किम् आसीत्, सः निद्रायामपि जानाति स्म यत् कश्चन छात्रः आगतः, सः निद्रायामेव आह्वयति, अन्तः आगच्छतु, सः आगच्छति, सः पाठयति। यस्मिन् दिने सः न पाठयति, दिनत्रयं यदि सः पाठनं कर्तुं न शक्नोति, सः रुग्णः भवति। तथा तस्य पुत्री जामाता यत्र आसन् ततः दूरवाणीं कृत्वा छात्राणां व्यवस्थां कुर्वन्ति। यदा सः एकं दिनं पाठयति स्वस्थः भवति, औषधेः आवश्यकता अपि न। तथा संस्कृतपाठनाय प्रतिबद्धाः जनाः अस्माकं भारतदेशे आसन्, ते अस्माकं प्रेरणापुरुषाः। तथा वयमपि संस्कृतपाठनाय, संस्कृतछात्राणां सर्वाङ्गीण विकासाय कटिबद्धाः भवामः। संस्कृतकक्षा, अस्माकं संस्कृतकक्षा वास्तविकरूपेण स्यात्, संस्कृतमाध्यमेन स्यात्, संस्कृतभाषाकक्षा स्यात्, केवलं विषययापनं न स्यात्। एतत् सर्वं मनसि निधाय वयं दृढसङ्कल्पं कुर्मः यत् संस्कृतविकासस्य मूलकेन्द्रं संस्कृतकक्षायाः अस्ति, तस्याः सञ्चालनं वयं संस्कृतमाध्यमेन एव करिष्यामः इति धिया एतत् सर्वं मया यदुक्तं तत् सामान्यमेव भवन्तः श्रुतवन्तः। अतः भवद्भ्यः सर्वेभ्यः अपि च मम वाचा शुद्ध्यर्थम् अवसरं प्रदत्तवद्भ्यः राजेश व्यास महोदयेभ्यः, अन्येभ्यः आयोजकेभ्यः, श्री गुरु गोविंद विश्वविद्यालय गोधरा विश्वविद्यालयस्य संस्कृत अध्यापक संघस्य सर्वेभ्यः कार्यकर्तृभ्यः अधिकारिभ्यश्च धन्यवादान् वितनोमि, विरमामि च। वदतु संस्कृतं, जयतु भारतम्। बहुत ही धन्यवाद आपका। और अब मैं आज के व्याख्यान के प्रतिभाव के लिए आदरणीय डॉक्टर मंजुला विरड़िया महोदया को आमंत्रित करूंगा कि आज के व्याख्यान के लिए अपना प्रतिभाव दें। नमः। આવે છે અવાજ મહેશભાઈ? હેલો, હા આવે છે, અવાજ આવે છે। नमः सभाए सभापतिभ्यश्च। श्री गोविंद गुरु यूनिवर्सिटी गोधरा के संस्कृत अध्यापक समूह द्वारा आयोजित अंतरजालीय व्याख्यान माला के पुष्प 31 के प्राण प्रेरणा मूर्ति माननीय कुलपति श्री प्रताप श्री चौहान साहेब जी, संयोजक श्री राजेश भाई व्यास साहेब, संचालक श्री महेश भाई एवं दिलीप भाई, और आज के व्याख्याता जो
हमारे साथ जुड़े हैं और भोपाल से जुड़े माननीय निराग तिवारी जी, और इस वेबिनार से जुड़े हुए मेरे संस्कृत विषय के अध्यापक मित्र, छात्र और सर्व विद्वज्जन। आज हमने सर को जो अविरत संस्कृत गिरा में सुना और संस्कृत भाषा से ही संस्कृत कक्षा का आयोजन करना चाहिए, ये विषय आपका प्रेरक विषय रहा। आज का आपका जो विषय था संस्कृत कक्षा, हम सब संस्कृत के अध्यापक हैं और संस्कृत भाषा से जुड़े हुए हैं, पर हम, आपने जैसे बोला संस्कृत भाषा संस्कृत माध्यम से ही पढ़ाना चाहिए, पर जो आपने प्रश्न रखे थे यही प्रश्न से हमारी बात शुरू करते हैं। तो सर्वप्रथम संस्कृत पढ़ाने के लिए संस्कृत भाषा का ज्ञान तो होना ही चाहिए और पठन पाठन की पद्धति का भी निर्वाह करना चाहिए। हम सब यहाँ सुनने वाले प्रायः सभी अध्यापक मित्र गुर्जर भाषा से जुड़े हुए हैं, हमारी मातृभाषा गुर्जर रही है और हमारी कक्षा भी गुजराती भाषा में ही हुई है। इसलिए अभी जो संस्कृत में ही संस्कृत भाषा का पाठन पठन करना ये रुचिकर लगता है। हम सब यही चाहते हैं कि संस्कृत का संस्कृत माध्यम से ही पाठन पठन होना चाहिए, पर अपितु कई विधाएं, कई प्रश्न आपने जो रखे हैं, यही प्रश्न सबके सामने भी अभी तक हुए हैं कि किस किस तरह से संस्कृत पाठन पठन की पद्धति का निर्वाह किया जाए। आपने बहुत सविस्तार रूप से बताया कि यदि संस्कृत भाषा का, संस्कृत का विकास करना हम चाहते हैं या हमारी संस्कृत भाषा में रही ज्ञान राशि का विश्व को याद दिलाना चाहते हैं, तो हमें संस्कृत माध्यम को आविष्कार करना चाहिए और संस्कृत माध्यम से पढ़ाना चाहिए। फिर भी कई विधाएं और छात्र की जो कक्षा लगती है, इनमें जब संस्कृत भाषा से संवाद या प्रतिसाद करने की बात आती है तो कई विधाएं हमारे सामने, कई प्रश्न हमारे सामने खड़े हो जाते हैं। इसलिए अभी जो गुर्जर देश ने चला है संस्कृत भारती के माध्यम से संस्कृत संभाषण के जरिए संस्कृत का स्थापन किया जाए, ये प्रयत्न हमारा सबका चलता है। फिर भी आपने जो बात रखी है इसका मैं निर्वाह करती हूँ। तो आपने बताया कि यदि संस्कृत भाषा का निर्वाह करके जो पाठन पठन किया जाए और पुरानी जो प्राचीन पद्धति हमारी थी इसका निर्वाह करते तो क्या होते। प्राचीन पद्धति से हमें पाठन पठन करने में जो दिक्कत है, आपने बताया कि आप कह रहे थे कि यदि विषय वस्तु का स्थापन करना है हमें, तो हमें कौन सी कक्षा में किस तरह का पाठन पठन करना चाहिए। तो आपने कई विधाएं सामने तुलनात्मक करके आपने पीपीटी में दिखाया कि यदि हम संस्कृत को प्राचीन भाषा की परंपरा से पढ़ाना चाहेंगे तो इस तरह का प्रयत्न करना पड़ेगा, या तो पुरानी भाषा से पढ़ने से क्या होगा। तो सर्वप्रथम आपने बताया कि यदि हम विषय पाठन करते या भाषा का पाठ करते तो विषय का पाठ करने से क्या होता है। तो आपने बताया कि साहित्य अध्ययन लक्षणम, या तब जब हम भाषा का पाठ करेंगे तो क्या होगा, तो भाषया व्यवहार लक्षणम, या विषय पाठ से अवगमनस्य प्राधान्य होगा, या भाषा पाठ से अभिव्यक्ति का प्राधान्य होगा। हम जानते हैं कि हमारे जीवन में अभिव्यक्ति मोस्ट इम्पोर्टेंट रहती है। यदि किसी का ज्ञान भाषा के लिए कम होगा, फिर अभिव्यक्ति वो स्पष्ट होती है, तो अभिव्यक्ति से उसका आत्मविश्वास बढ़ जाता है। और छात्रों को भी ऐसा होता है कि मैं संस्कृत संभाषण चलाती हूँ, हमारे कक्षा लगती है, तो बच्चों को संस्कृत में जब कुछ बोलने का कहते हैं तो उसका विश्वास बहुत बढ़ जाता है, पर बहुत ऐसी कम संख्या मिलती है। फिर भी हमें प्रयत्न तो करना चाहिए। और आपने बताया कि यदि विषय पाठ होता है तो अर्थस्य स्मृतो स्थापन होता है, अर्थ का हम स्थापन कर सकते हैं। पर जब भाषा पाठ होता है तो शब्दस्य प्रयोगस्य अभ्यास, शब्द का प्रयोग का अभ्यास होता है और शब्द ज्ञान छात्रों में वृद्धि पाता है। विषय पाठ से व्याख्यान माध्यमेन पाठनम होता है, और जब हम भाषा पाठ का स्वीकार करते हैं तो संवाद माध्यम का पाठन होता है, और संवाद से संहिता भी बढ़ती है। और आपने बताया कि आरंभ में एवं शुद्धता विषय आग्रह रखा जाता है विषय पाठ में,
जब पाठ भाषा पाठ होता है वहाँ आरंभ में धारा प्रवाहिता विषय का आग्रह नहीं रहता, फिर भी अच्छी तरह से पाठन पठन किया जा सकता है। आपने बताया कि यदि हम विषय पाठ रखते हैं तो विषय विवरण और पाठ यही बनता रहता है। जब भाषा पाठ का हम आग्रह रखते हैं तो हम उदाहरण द्वारा अपना पाठ प्रस्तुत कर सकते हैं और उदाहरण से जो छात्र है उसमें उसको संस्कृत के प्रति रुचि बढ़ जाती है। और आपने बताया कि शिक्षक केंद्र में रहता है यदि हम प्राचीनतम प्रणाली को अपनाते हैं विषय पाठ की, और यदि हम भाषा पाठ की प्रणाली को अपनाते हैं तो छात्र का प्राधान्य बढ़ जाता है और छात्र भी अपने आप में बीच बीच में संवाद करते हैं या कोई वस्तु चित्र का निदर्शन करते हैं तो उसका आत्मविश्वास बढ़ सकता है। इस तरह से हमें ये पद्धति जो प्राचीन पद्धति है उसमें पाठन पद्धति से बदलाव करके भाषा पाठ का निर्वाह करना चाहिए, ऐसा आपने अपने व्याख्यान में निर्देश किया। और दूसरा आपने बताया कि यदि हम इस कक्षा संस्कृत कक्षा से पढ़ाना चाहते हैं तो क्या और करना पड़ता है। तो पाठ संपादन की समस्या यह है या जो निर्वाह की बात है तो इसमें दो वस्तु का आपने निर्देशन किया कि संपादन जो करना है पाठ संपादन की पद्धति में और निर्वाह की पद्धति में। तो ये भी आपने बहुत अच्छी तरह से बता दिया कि संस्कृत का विकास कब किस तरह से हो सकता है। संस्कृत कक्षा में यदि हम संस्कृत भाषा से संस्कृत का निर्वाह करेंगे तो अच्छी तरह से होगा। और आपने जो संस्कृत भाषा में रुचि न होने पर भी विद्यार्थी को संस्कृत में कैसे पढ़ाना चाहिए और किस तरह से अपनी बात रखनी चाहिए, ये बहुत अच्छी तरह से आपने दिखाया। आपसे ने बताया कि भाषा संस्कृत भाषा है वो किस तरह से कौन कौन से बिंदु से अपने मुकाम तक हम पहुंच सकते हैं। तो इसके लिए आपने जो पीपीटी में दिखाया वो बहुत अच्छी तरह से रखा आपने अपना विषय कि यदि हमारी अभी कक्षा लगती है तो कई बच्चे संस्कृत माध्यम से आते हैं, गुजराती माध्यम से, हिंदी सभी माध्यम से होते हैं, तो उसकी जो प्रस्तुति है वो भिन्न भिन्न भाषाओं और खास करके हमारी मातृभाषा में बहुत रहती है। तो आपने बताया कि संस्कृत शिक्षा यदि इस तरह से दी जाए कि जब संस्कृत में संभाषण के अलावा किस तरह से पाठ्यक्रम रखा जाए और किस तरह से बालक को या छात्र को अपने ज्ञान की राशि दी जाए, तो आपने पारंपरिक शिक्षा के अधिगत और वर्तुल कक्षा के अधिगत दो बातें बताई। तो पारंपरिक कथा वस्तु या पारंपरिक हमारी जो प्रणाली है उससे थोड़ा हटके यदि हम बच्चों से संस्कृत में संवाद करें और पाठ्यक्रम में भी थोड़ा सा बदलाव लाके संस्कृत भाषा का प्रचार करें तो हम कह सकते हैं कि संस्कृत से भारत में संस्कृति का भी सम्मान होगा और संस्कृत भाषा विश्व भाषा बन सकती है। आपने बहुत अच्छी तरह से ये बात रखी है कि कक्षा किस तरह से चलाई जाए और कक्षा के माध्यम से यदि हम सोचे तो हम अध्यापक होते हुए छात्र को कौन कौन से मुकाम से कौन कौन से बिंदु से हम शिक्षा दे सकते हैं। तो आपने बहुत अच्छी तरह से अलग अलग बात रखी है और अंत में आपने जो गजानंद शास्त्री जी का उदाहरण दिया वो बहुत ही कृतज्ञ और प्रेरणादायक है, क्योंकि यदि बालक चाहे वही हम पढ़ाने लगे तो बालक की रुचि बढ़ जाती है। पर क्या करते हैं हमारे यहाँ निश्चित पाठ्यक्रम होता है और वो भी पाठ्यक्रम कई समय में संपूर्ण करने की अवधि होती है, उनको भी हमें ख्याल में रखना पड़ता है। यदि कोई ऐसी प्रविधा होती कि अध्यापक चाहे वही पाठ पठन करा सके और इस मुकाम से हम चल सके तो कई बिंदुओं से हम माप सकते हैं। पर ये सब बहुत अच्छा होते हुए भी कहीं हम भी बंद जाते हैं कि सब बात नहीं कर सकते। फिर भी संस्कृत का विकास के लिए हम ये चौकस कह सकते हैं कि आपने बहुत अच्छी तरह से अपना व्याख्यान प्रस्तुत किया और छात्र और शिक्षक के बीच किस तरह की कार्यवाही करनी चाहिए और किस तरह का संबंध बनाया जाए, ये आपने बहुत सुंदर तरीके से आपके व्याख्यान में प्रतिपादित किया। तो यहाँ सुन रहे मेरे सभी मित्र भी यही चाहेंगे कि आने वाले समय में हम भी यह कोशिश जरूर कर सकते हैं कि हमारे छात्रों को संस्कृत का पाठन पठन संस्कृत माध्यम के नजदीक जाके करा सके और अच्छी तरह से संस्कृत का सम्मान कर सके।
हम भी आशा करते हैं कि आने वाले दिन में ऐसा ही होगा। मैं श्री गुरु गोविंद यूनिवर्सिटी के संयोजक मित्र का बहुत ऋण अदा करती हूँ कि आपने हमें ये मौका दिया और सर की बात का चयन करने का भी हमें आज बहुत अच्छी तरह से मौका मिला। पर थोड़ा नेटवर्क की डिस्टरबेंस से मुझे आवाज़ बहुत क्लियर नहीं सुनाई दे रही थी, फिर भी मैंने कोशिश की है, जो मैं सुन सकी उसका इस तरह का मैंने अपना भाव रखा है। आप सभी को मेरा वंदन, नमो नमः, धन्यवाद। बहुत ही धन्यवाद आपका। अब व्यास साहब आभार विधि करते हैं या फिर कोई प्रतिज्ञा? व्यास साहब, हाँ आभार विधि કરી દી છે મહેશભાઈ પર વિધિ માટે જે કહું ને? હા, બીજું કોઈ આપણી સાથે નિરોલાજી જોડાયા છે કદાચ? હાજી, ગુરુજી જોડાયા છે આપણી સાથે। હાજી છે। मैं समादरणीय कृष्ण प्रसाद निरोला जी गुरु जी को विनती करूंगा कि वो आशीर्वचन दे। નથી આવતો એનો અવાજ? હરિઓમ બોલો ને મહેશ। હરિઓમ। હા સંભળાય છે? હા હા, હું હમણાં જોવા બેઠો, આપણે વિષયને મને ખ્યાલ જ નથી કયો વિષય છે। तो अब मैं डॉक्टर तेजल बहन बसावा को विनती करूंगा कि वो व्याख्यान की आभार विधि संपन्न करें। સર્વેભ્યો નમો નમઃ। અવાજ આવે છે? આવે છે। हाँ बिल्कुल આવે છે। सर्वेभ्यो नमो नमः। श्री गोविंद गुरु यूनिवर्सिटी गोधरा के संस्कृत अध्यापक द्वारा आयोजित संस्कृत ऑनलाइन व्याख्यान माला के आज के 31वें व्याख्यान पुष्प के अवसर पर आप सभी विद्वत जनों का मैं अभिवादन एवं प्रणाम करती हूँ। आज के हमारे वक्ता श्री प्रोफेसर लीला तिवारी जी का मैं बहुत बहुत आभारी हूँ कि जिन्होंने अपने ज्ञान को व्याख्यान के रूप में हमारे सामने प्रस्तुत किया है और संस्कृत संभाषण के माध्यम से संस्कृत भाषा का प्रचार एवं प्रसार शिक्षक एवं विद्यार्थियों का योग से ही संभव है। उन्होंने अपना व्याख्यान बहुत ही अच्छी तरह सरल एवं सहज तरीके से हमारे सामने रखा है। कैसे संस्कृत भाषा को पढ़ाया जाए, संज्ञात्मक शिक्षण, सृजन, मूल्यांकन, विश्लेषण, अनुप्रयोग, अवबोध एवं स्मरण आदि अनेक तरीकों से हम अच्छी तरह से संस्कृत को पढ़ा सकते हैं। परंपरागत शिक्षण एवं फील्ड वर्क से भी हम संस्कृत के प्रति छात्रों का प्रोत्साहन कर सकते हैं। उनका मैं बहुत हृदयपूर्वक समग्र संस्कृत व्याख्यान माला के समस्त परिवार से तरफ से आभार व्यक्त करती हूँ। खूब खूब आभार सर। साथ ही में सबसे पहले हमारे साथ जो हमेशा मार्गदर्शक के रूप में रहकर हमारे ऊपर अपनी प्रेरणा एवं आशीर्वाद बरसाते रहते हैं, ऐसे हमारे गुरुवर्य श्री चौकसी सर एवं श्री भट्ट महोदय का भी मैं कोटि कोटि प्रणाम एवं अभिवादन करते हुए उनका हृदयपूर्वक
आभार व्यक्त करती हूँ। अपनी व्याख्यान श्रेणी के आयोजक श्री डॉक्टर राजेश व्यास महोदय, समग्र व्याख्यान श्रेणी का सुचारू एवं सुंदर संचालन करने वाले डॉक्टर महेश पटेल महोदय एवं डॉक्टर दिलीप चौहान महोदय का भी मैं आभार व्यक्त करती हूँ कि जिनके इतने प्रयत्नों के कारण हम 1 महीने के ऊपर से इस विविध विद्वानों का व्याख्यान हम सुन रहे हैं, उनका ज्ञान हमें मिल रहा है, जिनके कारण ही हम इतने सारे लोग एक साथ जुड़े हुए हैं। उनका मैं तहे दिल से आभार व्यक्त करती हूँ। साथ ही हमारी यूनिवर्सिटी के वीसी डॉक्टर श्री प्रताप सिंह चौहान सर का भी मैं आभार प्रदर्शित करती हूँ कि जिन्होंने हमें यह व्याख्यान श्रेणी का लाभ प्राप्त करने का अवसर एवं अनुमति दी है और जो संस्कृत के प्रचार एवं प्रसार के लिए हर हमेशा हमारे साथी है। अंत में कार्यक्रम में प्रत्यक्ष एवं परोक्ष रूप से कार्यक्रम में सम्मिलित सभी विद्वज्जनों का भी मैं आभार व्यक्त करती हूँ। सभी मेरे गुरुवर्य का भी आभार प्रदर्शित करती हूँ। कोटि कोटि अभिवादन, प्रणाम अस्तु, नमो नमः। बहुत ही धन्यवाद आपका भगिनी। और अब नए अगले व्याख्यान में हम सब फिर से जुड़ेंगे। तब तक आप सभी को नमो नमः। कल्याण मंत्र। हम एक साथ कल्याण मंत्र गाएंगे। उसके बाद हमारा ये व्याख्यान यहाँ पर संपन्न होगा। कल्याण मंत्र। सुखिनः सन्तु सर्वे सन्तु भद्राणि पश्यन्तु मा कश्चित्